మీ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. गोभिर्जुष्टमयिजानिष्कन्दवेन्द्रविष्णोरणुसञ्जरेम नागस्य पृष्ठमपि संवदा नो वैष्णवीं लोकह्यवादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाभिभवे भवस्वमां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथकाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ शान्तिः शान्तिः शान्तिः। देवस्य त्वा सविदः प्रसवेश्विनोः बाहुभ्यां भूष्णो हस्ताभ्यागुं सरस्वत्यै वाचो यन्तुर्यन्त्रेणाग्ने स्वासाम्राज्ये नाभिषिच्यामीन्द्रस्य बृहस्पतेः स्वासाम्राज्ये नाभिषिञ्चामि। अमृताभिषेकोऽस्तु सुवर्णाभिषेकोऽस्तु महाराणी महालक्ष्मी महासरस्वती स्कन्दमातदुर्गाचरणारविन्दार्पणमस्तु। शान्तिः पुष्टिस्तुष्टिश्चास्तु। ॐ सप्तास्यासम्परिधयः त्रिसप्तसमिदः सुदाः देवाय यज्ञं तन्वानाः अपघ्नन् पुरुषं पशुम् उपैतमां देवदगः कीर्तिष्टमनिनाथः प्रादुर्भूतोऽस्ति राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। महाकाली महालक्ष्मी महासरस्वती स्कन्दमात्रे नमः। सकण्ठिकं परिधानवस्त्रं समर्पयामि। ॐ तं यज्ञं वरेषि प्रोक्षन्न पुरुषं जातमकृतः तेन देवा अयजन्त साध्याऋषयश्च ये शुद्धिपाशामलाञ्ज्येष्ठामलक्ष्मीरणामयाम्यहम् अभोतिमसमृद्धिं च सर्वान् मे गृहात्। महाकाली महालक्ष्मी महासरस्वती स्कन्दमात्रे नमः। उपवीतं समर्पयामि। नवरत्नयुते मया स्थिते कमनीये तपनीयपादुके सविलासविडम्बरद्वयं कृपया देवि तयोर्निधीयतां। महाकाली महालक्ष्मी महासरस्वती स्कन्दमात्रे नमः। दिव्यपादुके समर्पयामि। बहुभिर्गुरुलोपैः सादरं धूपयित्वा भगवति तव केशान् कङ्कतैर्मार्जयित्वा सुरभिरविन्दैश्चम्बकैश्चार्चयित्वा गरुडकनकसो कुङ्कुमं समर्पयामि। सुमङ्गलेर्यं मधोरिमागं समेत पश्यता सौभाग्यमस्यै दत्त्वा याधा संविपरेकना। महाकाली महालक्ष्मी महासरस्वती स्कन्दमात्रे नमः। समस्तसौभाग्यसुगन्धपरिमलद्रव्याणि समर्पयामि। जननिजम्बकतैलमिदं पुरोमदोपयुतं पटवासनं सुरभिगन्धयुतं चतुर्भुजे सपदि सर्वमिदं प्रतिगृह्यता। महाकाली महालक्ष्मी महासरस्वती स्कन्दमात्रे नमः। सुगन्ध महाकाल्यै नमः। पादौ पूजयामि। ॐ वाराह्यै नमः। लिङ्गे पूजयामि। ॐ ज्योत्स्नायै नमः। गाम्ने पूजयामि। ॐ ब्रह्माण्यै नमः। ऊरू पूजयामि। ॐ ब्राह्म्यै नमः। गुह्यं पूजयामि। ॐ पूजयामि। ॐ सुभद्रायै नमः कण्ठं पूजयामि। ॐ सर्वास्तुधारिण्यै नमः बाहून् पूजयामि। ॐ महासरस्वत्यै नमः मुखं पूजयामि। ॐ अनन्तायै नमः नेत्राणि पूजयामि। ॐ सुगन्धपरिमलायै नमः नासिकां पूजयामि। ॐ महाबलायै नमः ललाटं पूजयामि। ॐ महालक्ष्म्यै नमः शिरः पूजयामि। ॐ सर्वदेवस्तु।